भद्रं पशेम यक्षभिः जयत्राः स्थिरैरङ्गैस्तुष्टवागुं स्वस्तनोभिर्वसेमहि तं जदायु शतमिन्न शरदो अन्ति देवा जत्रा न शक्रजरसन्तनूनां महापुत्रासु जतपितरो भवन्ति मानो मध्यारिखता सुगन्ति अदितिद्यौ अदितिरन्तरिक्षमदितिर्माता स पिता स पुत्रः विश्वे देवा अदितिरपञ्चजना अदितिर्जातमदितिर्जानि त्वम् द्यौः शान्तिरन्तरिक्षगुं शान्तिः पृथिवी शान्तिरापः शान्तिः रोगदयः शान्तिः वनस्पतयः शान्तिः विश्वे देवा शान्ति ब्रह्म शान्तिः सर्वगुं शान्ति देव शान्तिः सामा शान्ति।